अग्ना विष्णु सजोषसे मावर्धन्तु वां गिरः द्युम्नेर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे दीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुपश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च म आधीतं च मे वाच्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे ज्ञानि च मे स्थानि च मे परुरुषि च मे शरीराणि च मे ज्यैष्ठ्यं च माधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राहुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे तुषश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपदं च मरुत्तं च मरुत्तिश्च मे कृत्तं च मे कृत्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियं च मे रुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे पदश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे वसूश्च मे सीरं च मे लयश्च मृतं च मे अमृतं च मे लक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे अभयं च मे सुगं च मे शयनं च मे सूषा च मे सुदिनं च मे ऊर्च मे सूनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे शक्तिश्च मे सपीतिश्च मे क्षिश्च मे दृष्टिश्च मे जैत्रं च म औभिद्यं च मे रयिश्च मे राजश्च मे पुष्टं च मे पुष्टिश्च मे दिवु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे पूयमाश्च मे नं च मे क्षुच्च मे बृहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्राश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियंगवश्च मे नवश्च मे श्यामाकाश्च मे दीवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सखताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे द्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च म आपश्च मे वीरुतश्च म औषधयश्च मे कृष्णपच्यं च मे कृष्णपच्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे स्विनो च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंशुश्च मे रश्मिश्च मे दाभ्यश्च मे अधिपतिश्च म उपागुंशुश्च मे दर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्धी च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मृदुग्रहाश्च मे विग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्तुतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पाग्मीपदश्च मे हार्योजनश्च मे विद्मश्च मे बर्हिश्च मे वेदिश्च मे दिष्ण्याश्च मे सृजश्च मे चमसाश्च मे ग्रावाणश्च मे सर्वश्च म उपरवाश्च मे ऋषभने च मे द्रोणकलशश्च मे वायव्यानि च मे पूतपृच्छ महाधवनीयश्च महाग्नेन्द्रं च मे हदृधानं च मे गृहाश्च मे सतश्च मे पुरोठाशाश्च मे पचताश्च मे वृतश्च मे सुगाकारश्च मे अग्निश्च मे कर्मश्च मेर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे द्यौश्च मे
शक्वरीरङ्गुलयोदिशश्च मे यज्ञेन कल्पन्तां मृच्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मृदुश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रगन्धरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रिभिश्च मे त्रिवी च मे दित्यवाच्च मे दित्योही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्योही च मे पष्ठवाच्च मे पष्टौही च म उक्षा च मे वसा च वृषभश्च मे देहच्च मे नट्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मेष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मेष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मेष्टाचत्वारिंशच्च मे वाचश्च प्रसवश्चापिजश्च क्रतुश्च सुभश्च गोर्थाजो विष्णयश्चान्द्यायनश्चान्द्यश्च भुवनश्च भुवनश्चाधिपतिश्च इठा देवहोर्मनुर्व्यग्निर्बृहस्पतिरुक्तामदानि शतंसशक्तिस्वे देवासूतवाजप्रतिविमातर्मामाहिगं सेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुपदिष्यामि मधुमतीं देवेभ्यो वाचमत्याचकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभाये पितरोऽनुमदन्तु ॐ शान्ति शान्ति शान्तिः ॐ